सीतापदे राम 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 श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंदा गोविंदा जय। चाणिकांत स्मरण जय जय राम राम। हर हर नमः पार्वती पदे हर हर महादेव। सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सकल साधु की जय। प्रसाद नारद पराशर पुंडरीक व्यास अंबरीश सुख भीष्मदाल्प्य रुक्मांगद अर्जुन वशिष्ठ विभीषणादीन पुण्यानिमान परम भागवतान् स्मरामि। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। நம்ம ஏற்கனவே கொஞ்ச நேரத்துக்கு முன்னாடி தான் முதல் நாள் பாராயணம் பூர்த்தி பண்ணோம். இப்போ ரெண்டாவது நாள் பாராயணம் அப்படியே இன்னைக்கே அப்படியே கண்டினியூ பண்ணலாம். ரெண்டாவது நாள் பாராயணம் தியான ஸ்லோகம் சொல்லிட்டு ஆரம்பிக்கலாம். ஏன்னா ரெண்டாவது நாள் பாராயணம் பண்றோம் இல்லையா, சப்தாகம் முறைப்படி பார்த்தா ரெண்டாவது நாள் கணக்குது. ஆனால் 3 நாள் ஆயிடுச்சு. நம்ம விட்டு தான் படிக்க முடியும். ஒரே ஆள் படிக்கிறது கொஞ்சம் கஷ்டமா இருக்கும். அதை விட்டு படிக்கணும். சரி. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीसात्यः सुमनसः सर्वार्थानाम् उपक्रमे यं कृतकृत्यः स्यूहतं नमामि गजाननं दौर्भिर्युक्ता चतुर्भिः स्फटिकमणिम् अयमक्षमालां तदा न हस्ते नैकेन पद्मं सिरमविशसुखं पुस्तकं चापरेण वासा कुन्त्यन्तु सङ्गस्फटिकमणिः वा वासमान असमान सामे भक्तेव देयं निवसद्वदने सर्वदा सुप्रसन्ना कूजन्तं राम रामेति मधुरं मधुराक्षरमारुह्य कविताशाखं वन्दे वाल्मीकि कोकिलं। जन्मात्यस्य यदो अन्वयात् इतरतश्च अर्थेषु अविज्ञस्वराट् तेने ब्रह्म हृदय आदि कवये मुह्यन्ति यत्सूरयः ते च वारिमृदां यथा विनिमयः यत्र त्रिसर्गामृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोचितकैतवो अत्र परमो निर्मत्सरणं सदां वेद्यं वास्तव अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परिस्वरः सत्यो हृत्यवरुध्यते अत्र कतिभिः शुश्रूषतिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुभमुखात् अमृतत्रवसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तम् अनुपेदमपेदकृत्यं त्वयि वायुनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवो विनेदुः तं सर्वभूतहृदयं मुनिम् आनतोऽस्मि यस्मानुभावम् अखिलश्रुतिसारं एकम् अध्यात्मदीपम् अतिथिदेशदां तमोन्तं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांग्रये। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परं। गोपिका जीवन स्मरणं गोविंद गोविंद जय। जानिकांत स्मरणं जय जय राम राम। ओम नमो भगवते वासुदेव ओम नमो भगवते वासुदेव ओम नमो भगवते वासुदेवाय। இப்போ நாம் ஸ்ரீமத் பாகவதத்தில் 3வது ஸ்கந்தத்தில் 12வது அத்தியாயம் பாராயணம் பண்ணோம். 11வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். 12வது அத்தியாயம் பாராயணம் பண்ணோம். अदत्वाविंशोऽध्यायः श्रीमद्भागवते तृतीय स्कन्धे अदत्वाविंशोऽध्यायः। मैत्रेय उवाच एवम् आविष्कृता शेष गुणकर्मोदयो मुनिं सविरदैवतं सम्राट् उवारदम् उवाचः। मनुर्वाच ब्रह्मा सुजातस्त्वमगतः युष्मान् आत्मपरीप्सया छन्दोमयस्तव विद्या योगयुक्तानलम्बडान् तत्र त्राणा असुजत् असुजच्चास्मन् 2 सहस्रात् सहस्रपात् हृदयं तस्य हि ब्रह्म शत्रमङ्गं प्रचक्षते अदो हि अन्योन्यम् आत्मानं ब्रह्म शत्रं च रक्षतः रक्षति स्माव्ययो देवः स यः सदसदात्मकः तव सन्दर्शनात् देवच्छिन्नामे सर्वसंशयाः यत् स्वयं भगवान् प्रीत्या धर्ममाहरि रक्षिषोः तिष्ठ मे भगवान् दृष्टो दुर्दशो यो अहदात्मनामे
दृष्ट्या पादरजस्पृष्टं शेषनामे भवदशिवं दृष्ट्या त्वयानुशिष्टो अहं ततश्चानुगृहो महान् अभाव्रतैः कर्णतन्त्रैः जुष्टा दृष्ट्योषधिर्गिरः स भवान् दुहितृस्नेह परिक्लिष्टात्मनो मम शोधमर्हसि दीनस्य साविधं कृपया मुने प्रियव्रत उत्तानपादोः स्वसेयं दुहिता मम अन्विच्छदे पदिं युक्तं वयशीलगुणादिभिः यदा तु भवदशीलः शुद्धरूपवयोगुणान् यदा तु भवतः शीलशुद्धरूपवयोगुणान् अशृणोन्नारदाद्येष त्वया सिद्ध कृतनिश्चया तत्प्रदिच्य त्वचा क्रियमां सत्ययो बहुहृदां मया सर्वात्मना अनुरूपां ते गृहमेदिषु कर्मसु उच्यतस्य हि कामस्य प्रतिवादो न शस्यते अभिनिर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः य उच्यतम् अनाश्रित्य कीनाशम् अभियाचते श्रीयते तत्यशस्पीदं मानश्च अपज्ञया हतः अहं त्वाशृणवं वित्पन् विवाहार्थं समुद्यतम् अधस्तु उपकुर्वाणः प्रत्तं प्रतिगृहाण मे ऋषिर्वाच भाडमुत्वाडकामो अहमप्रत्ताच्च दवात्मजा आवयोरनुरूपो असौ आत्यो वैवाहिको विधिः कामस भूय नरदेव दे अस्त्यः पुत्र्या समाम्नाय विदौ प्रदीतः केयेव दे तनयां रात्रियेद स्वयैव कान्त्या शिवदिं इव श्रियं यां हर्म्यपृष्ठे क्वणदङ्घ्रि शोभां विक्रीडितं खण्डुक विक्फलाक्षीं विश्वावसन्यपदत् स्वाहात् विमानात् विलोक्य सम्मोह विमूढचेताः तां प्रार्थयन्तीं रणललामम् असेविदाश्री चरणैरदृष्टां वत्समणरुच्च पदस्पसारं कोणान मञ्जेत बुधो अभियादाम् अधो भजिष्य समयेन सत्त्वं यावत्तेजो विप्रियात् आत्मनो मे अधो धर्मान् पारमहंस्य मुख्यान् शुक्लप्रोक्तान् बहुमन्ये अभिहिंसान् यदो अभवत् विश्वमिदं विचित्रं संस्थास्यते यत्र च भावदिष्टते प्रजापतीनां पतिरेष मह्यं परं प्रमाणं भगवान् अनन्तः मैत्रेय उवाच स उक्रदन्वन् नियदेव आपुपाशे आशिष्य दुष्टिम् अरविन्दनाभं दियोपगृह्णन् स्मितशोभितेन मुखेन चेदुरुलुपे देवहूत्याः स्व अनुज्ञात्वा व्यवसितं महिष्या दुहितस्फुटं तस्मै गुणगणात्याय तदोतुल्यं प्रहर्षितः सदरूप महाराज्ञे पारिबर्हान् महाधनान् ताम्बत्योः पर्यदात् प्रीत्या भूषावास परिच्छदान् प्रत्तं दुहितरं सम्राट् शत्रुक्षाय गदव्यतः ताम्बत्योः पर्यदात् प्रीत्या भूषावास परिच्छदान् प्रत्तं दुहितरं सम्राट् शतुक्षाय गदव्यतः उपगह्यश्च बाहुप्यम् औत्कण्ड्य उन्मदिताशयः असक्तमं सत्विरहं मुञ्चन् बाष्पकलां मुहुः आसिञ्जत् अम्ब वत्से आसिञ्जत् अम्ब वत्स इति नेत्रोदे दुहितु शिगाः आमन्त्रितं मुनिवरम् अनुज्ञात सहानुकः तदस्थिरतमारुह्य सपार्य स्वपुरं नृपः उभयो ऋषिकुल्यायाः सरस्वत्या सुरोदसोः ऋषीणाम् उपशान्तानां पश्यन् आश्रमसम्पदः तमाज्ञान्तम् अभिप्रेत्य ब्रह्मावत्त प्रजापतिं गीतसंस्तुतिवादित्रये प्रत्युदीयुः प्रहर्षिताः बर्हिष्मति नामपुरी सर्वसम्पत्समन्विता न्यवदन् यत्र रोमाणे यज्ञस्याङ्गं विदुन्वदः कुशाकाशस्त ये वासन् शश्वद्धरितवर्चसः ऋषयो ये पराभाव्य यज्ञज्ञान यज्ञमीजरे कुशकासमयं बर्हिः आस्तीर्य भगवान् मनुः अयजत् यज्ञपुरुषं लब्धस्थानं यदोपवं बर्हिष्मति नाम विभुर्यां निर्विश्य समावसत् तस्यां प्रविष्टभवनं तावत्र यमनाशनं सवर्य सप्रजक्कामान् उपजे अविरोधतः संगीयमाण सत्कीर्तिः शस्त्रिभिः सुरनायकैः प्रत्युषेषु अनुपत्तेन हृदा शृण्वन् हरे कदाः निष्णादं योगमायासु मुनिं स्वायम्भुवं मनुं यदा भ्रंशयितुं भोगा न शेखुर्भगवत्परम् अयादयामास्तस्यासन् यामास्वान्तर्यापणाः शृण्वदो ध्यायदो विष्णोः कुर्वदो ब्रुवदः कदाः शृण्वदो ध्यायदो विष्णोः कुर्वदो ब्रुवदः कदाः स एवं स्वान्तरं निञ्जे युगानां एकसप्ततिं वासुदेव प्रसंगेन परिभूतगतित्रयः शारीरा मानसा दिव्या वैयास ये च मानुषाः भौतिकाश्च कथं क्लेशा बाधन्ते हरिसंश्रयम् यपृष्ठमुनिभिः प्राह धर्मान् नानाविधान् शुभान् नृणां वर्णाश्रमणं च सर्वबोधहितः सदा एतत् आदिराजस्य मनोश्चरितमद्भुतं वर्णितं वर्णनीयस्य तदपत्योदिकं शृणु
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीय स्कंदे द्वाविंशोऽध्यायः। श्री हरे नमः, श्री हरे नमः, श्री हरे नमः। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानिकांत स्मरण, जय जय राम राम राम। राम राम राम। अथ त्रयोविंशोऽध्यायः। मैत्रेय उवाच पितृभ्यं प्रस्थिते साध्वी पदिमिङ्गितकोविदा नित्यं परिचरत्प्रीत्या भवानीव भवं प्रभुं निश्चम्बेन आत्मशौचेन गौरवेण तमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः विसृज्य कामं तम्पं च द्वेषं लोभम् अहं मदम् अप्रमत्तोद्यता नित्यं देजीयांसम् अदोषयत् सवै देवर्षिवर्यस्तां माणवीं समनुव्रतां दैवद्गरीयसपत्युः आशासानं महाशिशः हालेन भूयसाक्षामं कर्षितां व्रतचर्यया प्रेमगत्कथया वाचा पीडित कृपया प्रवृत्त कथं वच दुष्ट अहमत्य दपमानभिमानदायाः शुश्रूषया परमया परया च भक्त्या ये देहिनम् अयम् अतीव सुहृत् स्वेदेहो नावेक्षित समुचितः क्षपितुं मदत्ते यो मे स्वधर्मनिरतस्य दपस्समाधि विद्यात्मयोग विजिता भगवत्प्रसादाः तानेव ते मदनसेवण यावरुत्तान् दृष्टिं प्रपश्य वितराम् अभयान् अशोकान् अन्य पुनर्भगवतो ब्रुव उत्विजृम्भ विप्रंसितात्तरचनाः किं उरुक्रमस्य सीता सुभक्ष्म विभवन् दिशधर्मदोहान् दिव्या नरे दुरदिगान् नृप विक्रियाभिः एवं ब्रुवाणम् अपलाखिल योगमाया विद्या विचक्षणम् अवेक्ष्य पदादिरासित् संप्रश्रय प्रणय विक्पलया गिरेशत् क्रीडावलोक बलसत् हसिदाननाः। देवहुद्रुवाच रात्तं वदत् त्वचैर्षदत् अमोघ योग मायादिपे त्वयि विभो ततवैमि वर्तः यस्याप्यदाय समय सकृतं संगो भूयाद्गरीयसि गुणप्रसवत्सदीनां तत्त्वेऽधिकृत्यमुपशिक्षौ यदोपदेशं येनेष मे कर्षित अधिरिरं सया आत्मा सित्येदे कदमे कृतमनो भवदर्शिदाया दीनस्तदेश भवनं सदृशं विचक्ष्व। मैत्रेवाच प्रियाया प्रियमन्विच्छन् कर्तमयोगमास्थितः विमानं कामं शक्तः दर्ह्येवाविर् अशीकरत् सर्वकामदुगं दिव्यं सर्वरत्न समन्वितं सर्वत्युपचयोदर्कं मणिस्तंभिर उपस्कृतं दिव्योपकरणो वेदं सर्वकाल सुखावहं पट्टिकाभिः पताकाभिः विचित्राभिरलंकृतं षड्भिर्विचित्रमाल्याभिः मञ्जुसिञ्चत् षडङ्ग्रिभिः दुघुलक्षौमकौशेयैः नानावस्त्रैर्विराजितम् उपर्युपरि विन्यस्त नडियेषु पृथक् पृथक् क्षिप्तैकशिपुभिः कान्तं पर्यङ्गव्यजनासनैः तत्र तत्र विनिक्षिप्त नानाशिल्पोपशोभितं पद्ममरकतस्थल्या जुष्टं वित्रमवेदिभिः त्वात्सु वित्रमदेहल्या बादं वज्रकपाडवत् शिखरेषु इन्द्रनीलेषु हेमकुम्भैरधिश्रितं चक्षुष्मत् पद्मराहाक्रियैः वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैदानिः महार्हिर्हेमदोरणैः हंसपारावदभ्रातैः तत्र निगूजितं कृत्रिमाणमन्यमाणैः स्वान् अधिरुह्य च विहारस्थान विश्राम संवेश प्रांगणाचरैः यदोपजोषं रचिते विस्मापणं युवात्मनः ईतृगृहं तत्पश्यन्ति नादिप्रीतेन चेतसा सर्वबोधाशया विज्ञः प्रावोचत् कर्तमः स्वयं निमज्जास्मिन् हृदये भीरो विमानमिदमारुह इदं शुक्लकृतं तीर्थम् आशिषाम यापकं गुंड्रणां सा तद्वत्तुः समादाय अच कुवलयक्षणा सरजं विप्रदे वासो वेणिबोधां च मुत्तजान् अंगं च मलभंगेन संजन्नं सबलस्तनम् अविवेश सरस्वत्याः सरशिव जलाशयं शान्त सरसिवेश्मस्ताः सदानि दशकन्यकाः सर्वा किशोरवयसः तदर्शो उद्बलगन्धयः तां दृष्ट्वा सहसोत्थाय प्रोच्युः प्राञ्जलि स्त्रियः तां दृष्ट्वा सहसोत्थाय प्रोच्युः प्राञ्जलयः स्त्रियः वयं कर्म करिस्तुभ्यं सादिनः करवाम किं स्नानेन तम् हार्केन स्नापयित्वा मनस्विनीं तुहोले निर्मले नूत्ने तदुरस्यैन च मानदाः भूषणानि परात्यानि पर्यांसित्युमन्ति च अन्नं सर्वगुणोपेतं भपाणं चैवामृतासुभम् अथादर्श्य युष्ममात्मानं शक्विनं विरजाम्बरं वरजं कृतस्वस्त्यैनं कन्याभिर्बहुमानिन्दं स्नातं कृतशिरस्नानं सर्वाभरणभूषितं निष्कक्रीवं वलयिनं कूजत् काञ्चननोपरं शून्यो अध्यस्तया काञ्च्या काञ्चन्या बहुरत्नया
आर्यन च महार्घ्येन रुचिकेन च पोषितं सुदुदा सुप्रभास लक्ष्मण स्निग्धाभाङ्गेन चक्षुषा पद्मघोषस्पृदा लीलैर् अलकश्च रसन्मुखं यदा सस्मार ऋषभं ऋषीणां दयितं पदिं तत्र चास्ते सह स्त्रीभिः यत्रास्ते स प्रजापतिः भर्तुपुत्रस्तात् आत्मानं स्त्रीसहस्रवृदं तदा येषां यतत्योगगतिं संशयं प्रत्यपत्यत सदां कृतमलस्नानं विप्राजन्तीम् अपूर्ववत् आत्मनो विप्रतिं रूपं सर्वदि संविदरुचिरस्तनिम् इत्यादि सहस्रेण सेव्यमानं सुवासिसं जातभावविमानं तदा आरोहत् अमित्रहन् तस्मिन् अलुप्तमहिमा प्रियानुरक्तो विद्याधरीभिरुपचीर्णे अवुर्विमाने बप्राज उत्कच कुमुद् गणवान् अभिच्यः ताराभिरावृत इवोडुपतिर्नभस्तः तेनाष्टलोकपविहार कुलाचलेन्द्र द्रोणेषु अनङ्गं सगमारुत सौपकासु चित्तिर्निधो चिदुनिपाद शिवस्पणासु रेमे चिरं दणदवल्ललनावरुदि रेमे चिरं दणदवल्ललनावरुदि रेमे चिरं दणदवल्ललनावरुदि वैश्रम्भके सरसने नन्दने पुष्पपत्रके मानसे चैत्र इत्येच्यस रेमे रामया रतः प्राजुष्णा विमानेन कामकेन महीयस वैमानिकान् अत्यसेत चरं लोकान् गदानिलः किं दुरापादनं देशं पुंसाम् उत्तामचेतसां तैरासदस्तित्तपतः चरणो व्यसनात्ययः प्रेक्षयित्वा भुवोकोलं पत्न्यै यावान् स्वसंस्थया बह्वाश्चर्य महायोगी स्वाश्रमायन्यवर्तत विभज्जन पद आत्मानं मानवीं सरदोत्सुकां रामं निरमयन् निरेमे वर्षभूहान् मुहूर्तवत् तस्मिन् विमान उत्कृष्टां शय्यां नृतिकरीं श्रिता न च अबुध्यत उक्तं कालं पत्याभिच्छेन सङ्गता एवं योगानुभावेन तम्पत्य रममाणयोः शतं जदीयो शरदः कामलालसयोर्मनाक् दस्यामादत्तरेतस्तां भावयन् आत्मना आत्मवित् नोदा विदाय रूपं स्वं सर्वसङ्कल्पविद् विभुः अदसा सुशिवे सत्यः देवहूतिस्त्रिय प्रजाः सर्वस्ताश्चारु सर्वाङ्ग्यः लोहित उत्पलगन्तयः पदि प्रव्रजिष्यन्तं तदा आलक्ष्य सदी स्मयमाना विक्लवेन हृदयेन विदूयता लिखन्त्यातो मुखी भूमिं पदा नखमनिश्रिया उवाचलितां वाचं निरुत्याश्रुकलां शनैः देवहूतिर्वाच सर्वं तद्भगवान् मह्यम् उपवाह प्रतिश्रुतम् अदापि मे प्रपन्नाय ओ अवयं तादुमर्हसि ब्रह्मन् दुहितृभ्यस्तुभ्यं विमृक्त्या पतयः समाः कच्चित् स्यान्मे विशोगाय त्वयि प्रव्रजिते वनं वेदापदालं कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थ प्रसंगेन परित्यक्त परात्मनः इन्द्रियार्थेषु सज्जन्त्या प्रसंगस्त्वयि मे प्रभो इन्द्रियार्थेषु सज्जन्त्या प्रसंगस्त्वयि मे कृतः अजानन्त्या परं भावं तदाप्यस्तु अपयाय मे संगोय संस्कृते हेतुः असुत्सु विहितो अधिया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते न हयत्कर्म धर्माय न विराहाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृदो हि सः साहं भगवतो नूनं वञ्चिता माया दृढं यद्वां विमुक्तितं प्राप्य न मुमुक्षेय बन्धनात् श्री हरये नमः श्री हरे नमः श्री हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ चतुर्विंशोऽध्यायः मैत्रोवाच निर्वेदवादिनीं एवं मनोदुहितरं मुनिः दयालु शालिनीमाह शुक्ल अभिव्याहृतं स्मरन् ऋषिवाच मा हितो राजपुत्रित्वम् आत्मानं प्रत्यनिन्दिते भगवंस्ते अक्षरो गर्भम् अधुरात् सम्प्रपत्स्यते सदुर्प्रदासि पत्रं ते तमेन नियमेन च तपोद्रवेण दानश्च श्रद्धया च स्परं भज स त्वया आराधितः शुक्लो विदन्वन् मामकं यशः चेत्तमे हृदयग्रन्थिम् औदर्यो ब्रह्मभावनः मैत्रेवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूढस्थम् अभजत् गुरुं तस्यां बहुदिने काले भगवन् मधुसूदनः पार्थवं वीर्यमापन्नः जज्ञे अग्निरिव वादारुणि अवादयं तथाभ्यम्नि वादित्राणि गणागणः गायन्तित्तं स्म गन्धर्वा नृत्यन्ति अप्सरसो मुदा वेदसुमनसो दिव्यः केचरिरभवर्जिताः प्रसेदश्च दिशः सर्वा अम्बांसि च मनंसि च तत्कर्तमाश्रमपदं सरस्वत्यपरिषदं स्वयंभू साहं ऋषिभिः मरीच्यादिभिरप्ययात् भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुघ्न तत्त्वसंख्यान विज्ञप्त्यै
जातं विद्वान् अजस्वराट् सभाजयन् विशत्तेन चेदसा तच्चिकीर्षितं प्रहस्यमाणरसुभिः कर्तव्यं चेदम् अप्यदात् ब्रह्मोवाच त्वया मे अभिचितिस्तात् कल्पिता निर्जलीगतः यन्मे सञ्चक्रुहे वाक्यं भवन्मानतमानयन् एतावत्येव शुश्रूषा कार्या पितृपुत्रगः बाढमिति अनुमन्येत गौरवेण उरवचः इमा दुहितर सभ्य दववत्स सुमत्यमः सद्गमेदं प्रभावैः स्वैर्ब्रह्मयिष्यन्ति अनेकदा अधस्तं ऋषिमुख्योऽप्य यदा शीलं यदा रुचि आत्मजा परिदेह्यत्य स्त्रीणीः यशोभुवि वेदाहमात्यं पुरुषम् अवतीर्णं सोमायया बोधानं सेवदिं देहं विप्राणं कपिलं रुमुने ज्ञानविज्ञानयोगेन कर्मणाम् उत्तरन् जडाः हिरण्यकेश पद्माक्षः पत्रमुत्रा पदाम्बुजः एष मानवीदे गर्भं प्रविष्टकैडवार्तनः अविद्या संशयग्रन्थिं चित्वागाम विसरिष्यति अयं चित्तगणाधीशः सांख्याचार्यैः सुसम्मतः लोके कपिल इत्याख्यां गन्तादे कीर्तिवर्तनः मैत्रेयवाच दाभास्वास्यं जगत्सृष्टा कुमारः सहनारदः हंस हंसेन यानेन त्रिधाम परमं जयौ पदे सदत्वदौ सत्तः कथमस्तेन चोदितः यदोदितं स्वदुहितृः प्रादत्स्वशुचां ततः मरेचये कलां प्रादात् अनसूयाम् अदात्रये सत्ताम् अंगिरसे अयचत् पुलस्त्याय हविर्भुवं पुलहाय गतिं युक्तं क्रदवेच्च क्रियां सदिं क्यादिं च पृगवे अयचत् वसिष्ठायाप्यरुन्धतिम् अदर्वणे अदतश्चान्तिं यया यज्ञ विदन्यते विप्रश्रवन् कृतत्वाहन् साधारण समलालयत् तदस्तर्षय सत्तः कृतदाराणि मन्त्रियतं प्रतिष्ठानन्दिमावर्णाः प्रादिष्ठानन्दिमावर्णः स्वं स्वं आश्रममण्डलं स च अवतीर्णं त्रियुगम् आज्ञाय विबुधर्षभं विविक्तोपसङ्गम्य प्रणम्य समापाशत अहो पापच्यमानानां निरय स्वैरमङ्गलैः कालेन भूयसा नूनं प्रसिदन्ति देवतः बहुजन्म विभक्वेन सम्यक् योग समाधिना द्रष्टव्यदन्त यदयः शून्यागारेषु यत्पदं स एव भगवानत्य हेलनं नहनयनः गृहेषु जातग्राम जानं यस्पाणं पक्षपोषणः स्वीयं वाक्यमृतं कर्तुम् अवतीर्णो असि मे गृहे चिकित्सु भगवान् ज्ञानं भक्तानां मानवर्तनः तान् जयपते अविरूपाणि रूपाणि भगवंस्तव यानि यानि च रोचन्ते स्वजनानाम् अरूपिणः त्वां सुरभिस्तत्व बुभुत्सयात्त सदा विवादार्हण पादपीडम् ऐश्वर्य वैराग्य यशो अवबोध वीर्य श्रियापुत्तमहं प्रपत्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवृद्धं लोहपालम् आत्मानं बुद्ध्यानं कद प्रपञ्चं स्वच्छन्द शक्तिं कपिलं प्रपत्ये अस्माभिपृच्छात्यपदिं प्रजानं पयापदीर्न उदाप्त कामः परिव्रजत्त पदवीम् आस्थितो अहं चरिष्ये त्वां हृदि युञ्चन् विशोगः श्री भगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अदा जने मया दुप्त्यं यदवोचं मृदं मुने एतन्मे जन्मलोके अस्मिन् मुमुक्षूणां दुराशयात् असङ्ख्यानाय तत्पाणं सम्मदाय आत्मदर्शने एष आत्मपदो अव्यक्तो नष्टकालेन भूयसा तं प्रवर्तयितुं देहम् इमं वित्ति मया बृहदं कश्च कामं मया अपृष्टो मयि संयस्तकर्मणा जयं मृत्युम् अमृतत्वाय मां भज माम् आत्मानं स्वयं ज्योतिः सर्वबोधगुहाशयम् आत्मन्यवात्मना वीक्ष्य विशोको अभयं ऋच्छसि मात्र आध्यात्मिकं विद्यां श्रमणीं सर्वकर्मणां विदरिष्ये यया चासु भयं चादितरिष्यति मैत्रेयवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्यं प्रीतः वनमेव जगामः व्रतं च आस्थितो मौनम् आत्मैक शरणो मुनिः यत्संग व्यसर्तक्षोणिम् अणक्रीरनिकेतनः मनोब्रह्मणि युञ्चानो यतत् सतसतपरम गुणापासे विघ्न एक भक्त्यानुभाविते निर्हंकृति निर्ममश्च यत्तंत समतृक् स्वतृक् प्रत्यक् प्रशांत धीरः प्रशांतोर्मिर्योदतिः वासुदेवे भगवती सर्वज्ञ प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अवश्यत् सर्वभूतानि भगवत्यविचात्मनि इच्छाद्वेषविहीनेन सर्वत्र समुचेतसा भगवद्भक्तियुक्तेन प्राप्त भागवती गतिः श्री हरे नमः श्री नमः श्री नमः गोविंदा जीवन स्मरण गोविंद गोविंद अध पंचविंशाध्यायः शृणुवाच शृणुवाच अध पंचविंशाध्यायः शृणुवाच कपिलसत्त्वसंख्यात भगवानात्ममायया जात स्वयं अज साक्षात् आत्मप्रज्ञप्तये नृणां न कस्य वर्ष्मण पुंसां वरिं न सर्वयोगिनां विश्वदो सुदेवस्य भूरि
तृप्यन्ति मे असवः यत्पितत्ते भगवान् स्वच्छन्द आत्ममायया दानि मे शतदानस्य कीर्तन्यान् अनुकीर्तय सुदुवाच तैपायन सहस्तेवं मैत्रेयो भगवंस्तदा प्राहेतमित्रं प्रेत अन्वीक्षिक्याम प्रचोदितः मैत्रेयोवाच पितरि प्रस्थिते अरण्यं माधुः प्रियचिकित्सया तस्मिन् बिन्दुसरे अपात्सित् भगवान् कपिलः किल तमासीनम् अकर्माणं तत्त्वमार्गाग्रदर्शनं स्वसुतं देवहूत्याः तादुः संस्मरति वचः देवहूतिर्वाच निर्भिन्नानितरां भूमन् असदिन्द्रियदर्शनात् येन सम्भाव्यमानेन प्रबन्नान्तं तमः प्रभो तस्य त्वं तमसो अन्तस्य दुष्पारस्यात्य पारगम सचक्षुर्जन्मणामन्ते लब्धमे त्वदनुग्रहात् य अद्य भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्तस्य चक्षुः सूर्य इवोदितः अदमे देव सम्मोहम् अवाक्रष्टुं त्वमर्हसि यो अवग्रहो अहं ममेदि इत्येतस्मिन् ज्योतिषस्त्वया अहं ममेदि इत्येतस्मिन् योजितस्त्वया तं त्वा कदाहं शरणं शरण्यं स्ववृत्य संसार धरो कुडारं जिज्ञासयाहं प्रकृते पुरुषस्य नमामि सद्धर्म विदां वरिष्ठं मैत्रेयोवाच इति स्ममाधुर्निरवत्यमीप्सितं निशम्य पुंसाम् अपवर्गवर्तनं धियाभिनन्त्यात्मपदां सदां गतिः बभाष ईषत् स्मितशोभिताननः श्रीभगवानुवाच योग आध्यात्मिकपुंसां मदो निश्चयसाय मे कपिलोपदेशम् श्रीभगवानुवाच योग आध्यात्मिकपुंसां मदो निश्चयसाय मे अत्यन्तो भरति अत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमवोचं पुराणके ऋषीणां शोधकामानां योगं सर्वाङ्गनैपुणं चेतकल्पस्य पन्थाय मुक्तये चात्मनो मदं पुनेशशक्तं भन्ताय रथं वा पुंसि मुक्तये अहममाभिमानोत्तैः कामलोपादिभिर्मलैः वेदं यदा मनत्सुक्तम् अदुःखम् असुखं समं तदा पुरुष आत्मानं केवलं प्रकृते परं निरन्तरं स्वयं ज्योतिः अनिमानम् अखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत् उदासीनं प्रकृतिं च हदौजसं न युज्यमानया भक्त्या भगवत्यखिलात्मनि शत्रुषो अस्ति शिवपन्था योगिनां ब्रह्मसिद्धये प्रसंगम अचरं पाशम् आत्मनः कवयो विदुः स एव साधुषो कृतः मोक्षद्वारम् अपावृतं तिदिक्षव कारुणिकाः सुहृद सर्वदेहिनाम् अजातशत्रवः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढं मत्कृते त्यक्तकर्माणः त्यक्तस्वजनबान्धवाः मदाश्रया कदा मृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधस्तापा नैदान् मत्कथचेतसः दयेदे साधवः सात्ति सर्वसङ्गविवर्जिताः सङ्गस्तेषादिते प्रात्यः सङ्गदोषहराहिते सदां प्रसङ्गर्मम वीर्य संविदो भवन्ति हृत्कर्णरसायना कदाः तज्जोषणात् आसु अववर्गवत्मनि शतरतिर्भक्तिरनुक्रमिष्यति तज्जोषणात् आसु अपवर्गवत्मनि शतरतिर्भक्तिरनुक्रमिष्यति भक्ति अपमञ्चात् विराग इन्द्रियात् कृष्णसुधान् मद्रचनान् चिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तः यदेष्यते रुचिभिर्योगमार्गैः असेवयायं प्रकृतिर्गुणानां ज्ञानेन वैराग्य विजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानम् इहावरुन्ते देवहूतिर्वाच काचित् वैयुज्यता भक्तिः कीदृशी मम गोचरा यया पदन्ते निर्वाणम् अंजसान्वाष्णवा अहं यो योगो भगवद्बाणो निर्वाण आत्मस्तुयोदितः कीदृशकदिच्चाङ्गानि यतस्तत्त्व अवबोधनं तदेतन्मे विजानीहि यदाहं मन्दतिर्हरे सुखं बुज्येय दुर्बोधं योष भवदनुग्रहात् मैत्रेयोवाच विदित्वार्थं कपिलो माधुरित्वं जातस्नेहो यत्र तन्वा अभिजातः तत्त्वाम्नायं यत् प्रवदन्ति सांख्यं प्रोवाच वै भक्तिविधानयोगं श्रीभगवानुवाच देवानां पुनर्लिङ्गानाम् अनुश्रविककर्मणां सत्वं जैवैकमनसः प्रत्ये स्वाभाविकी तुया अनिमित्ता बाहवती भक्ति सिद्धिर्गरीयसी चरयत्याशया कोशं निखिन्नमनलो यदा नैकात्मदां मे स्पृहयन्ति केचित् मत्पादसेवाभिरता मदीहाः ये अन्योन्युतो बाहवदा प्रसज्य सभाजयन्ते मम पौरुषाणि
ये अन्योन्यतो बाहवदा प्रसज्य सभाजयन्ते मम पौरुषाणि पश्यन्ति देमे रुचिराण्यम्ब सन्तः प्रसन्नवक्त्रा अरुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साहं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीय अवयवे उदार विलासहासेक्षित वामसुक्तिः हृदात्मनो हृदप्राणं च भक्तिः अनिच्छतो मे कदिमन्वीं प्रयुङ्क्ते अदो विभूति मम माया विनस्ताम् ऐश्वर्यम् अष्टाङ्गम् अनुप्रवृत्तं श्रियं बाहवतीं वास्पृहयन्ति मात्रां परस्य मे दे अश्नुगदे तु लोके न कर्किचिन्न मत्परा शान्तरूपे नङ्क्ष्यन्ति नो मे अनिमिषुलेडिहेदिः येषामहं प्रिय आत्मा सुतश्च सखा गुरु सुहृदो दैवमिष्टम् इमं लोकं तदैवामुम् आत्मानम् उभयायिनम्। आत्मानमनुगे चेह ये राय पशवो गृहः विसृज्य सर्वान् अन्यांश्च मामेवं विस्फुतो मुखं भजन्ति अनन्यया भक्त्या तान् मृत्युर्अधिभारये नान्यत्र मद्भगवतः प्रधानपुरुषेस्परात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयात् पादिपादोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निः मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्ति अकुतोभयम् एतावनेव लोकेऽस्मिन् पुंसं निश्चयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम्। इति श्रीमद्भागवते महापुराणे परमहंससंहितायां तृतीयस्कन्धे कपिलयोपाख्याने पञ्चविंशत्ययः श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम। साधु मंदिर की जय। अदषड्विंशत्ययः श्री भगवानुवाच अदिदेशं प्रवक्ष्यामि तत्पाणं रक्षणं पृथक्। श्री भगवानुवाच अदिदेशं प्रवक्ष्यामि तत्पाणं रक्षणं पृथक् तद्विदित्वा विमुच्येत पुरुषप्राकृतिर्गुणैः ज्ञाननिश्चयसार्थाय पुरुषस्य आत्मदर्शनं यदा वर्णये तत्ते हृदयग्रन्थिभेदनम् अनादिरात्मा पुरुषः निर्गुणप्रकृतिपरः प्रत्यक्तामा स्वयं ज्योतिः विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मं दैवीं गुणमयं विभुः यदृच्छयैवोपगदाम् आप्यपत्यत लीलया गुणैर्विचित्रा सृजति स्वरूप प्रकृतिं प्रजाः विलोक्यमुमुहे सत्यः स इह ज्ञानगुहया एवं पराविद्यानेन कर्तृत्वं प्रकृतेपमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संस्कृतिर्पन्तः पारतन्त्र्यं च तत्कृतं भवत्यकर्तुर्यस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृते परं देवहुर्वाच प्रकृते पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसश्च यथात्मकम्। श्री भगवानुवाच यत्र त्रिगुणम् अव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुर् अविशेषं विशेषवत् पञ्चभिर्ब्रह्म सदुभिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूराव अग्निर्मरुन्नभः तन्मात्राणि च धावन्ति गन्धादीनि मदानि मे इन्द्रियाणि दशश्रोत्रं त्वक्तृक् रसननासिकाः वाक्करो चरणो मेत्रं पायुर्दशम उच्यते मनोबुद्धिरहङ्कार चित्तमित्यन्तरात्मकं चतुर्थलक्ष्यते विभेदो नृत्यलक्षणरूपया एतावनेव संख्यातः ब्रह्मणा सगुणस्य सन्निवेशो मया प्रोक्तः यः कालपञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेघे यदोभयम् अहङ्कार विमूढस्य कर्तुः प्रकृतिमीयुषः प्रकृते गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यदस्य भगवान् काल इत्युपलक्षितः अन्धपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्पाणं भगवान् आत्ममायया दैवाक्षुभितर्मिण्यां स्वस्यां योनौ परपुमान् आदत्ते वीर्यं सासूद महत्तत्त्वं हिरण्मयं विश्वमात्मकदं व्यञ्जन् गूढस्थो जगदङ्कुरः स्वतेजसा अभिपत् तीव्रम् आत्मप्रस्पावनं तमः यत् सत्त्वगुणं स्वच्छं शान्तं भगवत्पदं यदा हृवासुदेवाक्यं चित्तं तन्महदात्मकं स्वच्छत्वम् अविकारित्वं शान्तत्वम् इति चेतसः स्वच्छत्वम् अविकारित्वं शान्तत्वम् इति चेतसः पृथ्वीर्लक्षणं प्रोक्तं यदापं प्रकृतिपरा महतत्वात् विगुर्बाणात्
भगवद्वीर्य संभवात् क्रियाशक्तिर अहंगार स्त्रीवृतः समपत्यते वैगारिकस्तैजसश्च तामसश्च यदोभवः मनसश्चेन्द्रियाणां च बोधानं महदामपि सहर्षसरसं साक्षात् यमनन्तं प्रचक्षते संघर्षणाख्यं पुरुषं बोधेन्द्रियमनोमयं कर्तृत्वं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वं यदि वा स्यात् अहङ्कृतेः वैगारिकात् विगुर्वाणात् मनस्तत्त्वम् अजायते यत् संकल्पविकल्पाप्त्यं वर्तते कामसम्भवः यत् विदुर्हणिरुक्ताख्यं ऋषिगाणम् अधीश्वरं सारदिन्दिवरस्यामं सम्राट्यं योगिभिः शनैः तैजसात्विकुर्बाणात् बुद्धितत्त्वम् अबुत्सति द्रव्यस्फुरण विज्ञानम् इन्द्रियाणाम् अनुग्रहः संशयाद विपर्यासो निश्चय स्मृतिरेव च स्वाव इत्युच्यते बुद्धेः लक्षणं वर्तते पृथक् तैजसान् इन्द्रियाण्येव क्रियाज्ञान विभागसः प्राणस्य हि क्रियाशक्तिः बुद्धिर्विज्ञानशक्तिता तामसाश्च विकुर्बाणात् भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत् तस्मात् नभश्रोत्रं तु शब्दगम् अदाशयत्वं शब्दस्य दृष्टलिङ्गत्वम् एव च तन्मात्रत्वं च नभसः लक्षणं कवयो विदुः बोधानं चित्रतातृत्वं बहिरन्तरम् एव च प्राणेन्द्रिय आत्मदिष्ण्यत्वं नभसो वृत्तिलक्षणं नभस शब्द तन्मात्रात् कालगत्या विकृपतः स्पर्श अभवत्तदो वायुस्त्वक् स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च सौत्यम् उष्णत्वम् एव च एतस्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्पतः चारणं व्यूहणम् प्राप्तिः नेतृत्वं द्रव्यशक्तयोः सर्वेन्द्रियाणाम् आत्मत्वं वायो कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरिदात्तभूत् समत्थितं ततस्तेजसक्षु रूपबलम्पणं द्रव्याकृतित्वं गुणता व्यक्ति संस्थात्वम् एव च देजस्त्वं देजसात्ति रूपमात्रस्य वृत्तयः द्योतनं पचनं पाणमदनं हिममर्तनं देजसः वृत्तयस्तेजः शोषणं श्रुतडेव च रूपमात्रात् विकुर्बाणात् देजसो दैवचोदितात् रसमात्रम् अभूत् तस्मात् अम्बो जिह्वा रसग्रहः कषायो मधुरस्तिक्तः कट्पम्ल इति नैकता बौद्धिकाणां विकारेण रसएको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणानाप्यायनोऽन्तरं ताभावनोदो भूयस्त्वम् अम्बसो वृत्तयस्त्विमाः रसमात्रात् विकुर्बाणात् अम्बसो दैवचोदितात् गन्धमात्रम् अभूत् तस्मात् प्रत्यक्राणस्तु गन्धकः करम्बबोधि सौरभ्य शान्त उक्राम्लादिभिः पृथक् द्रव्य अवयव वैषम्यात् गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सत्विशेषणं सर्वसत्त्वगुणभेदः पृथिवीवृत्तिलक्षणम् अभवगुणविशेषार्थो यस्य तत्श्रोत्रमुच्यते वायुर्गुणविशेषार्थो यस्य तत्स्पर्शनं विदुः तेजोगुणविशेषार्थो यस्य तच्चक्षुरुच्यते अम्बोगुणविशेषार्थो यस्य तत्रसनं विदुः भूमिर्गुणविशेषार्थो यस्य घ्राण उच्यते परस्य दृश्यते धर्मो ह्यपरस्मिन् समन्वयात् अधो विशेषो भावानां भूमौ एव उपलक्ष्यते एतान् असंहत्य यदा महदादीनि सप्तवै कालकर्म गुणभेदः जगदादिर् उपाविशत् अधस्तेनानुवित्येभ्यो युक्तेभ्यो अण्डछेदनम् उत्थितं पुरुषोदयस्मात् उदतिष्ठत् असौ विराट् एतदण्डं विशेषाख्यं क्रमवृत्तैर्दशोत्तरैः द्वयादिभिः परिवृतं प्रधानेन आवृतैर्बहिः यत्र लोकविधानो अयं रूपं भगवतो हरिः हिरण्मयात् अण्डकोशात् उत्थाय सलिलेशयात् तमाविश्य महादेवः बहुधा निर्विभेदकं निर्वित्यदास्य प्रथमं मुखं वाणी तदा अभवत् वाण्या भक्ष्णीरथो नासे प्राणो अधो घ्राणगेर्योः प्राणात् वायुर् अवित्येताम् अक्षिणी चक्षुरेदयोः तस्मात् सूर्योऽव्यवित्येताम् कर्णो श्रोत्रं तदोदृशः निर्विभेद विराजस्त्वक् रोमस्पर्शपातयस्ततः विराजस्त्वक् रोमस्पर्शपातयस्ततः अदौषधयश्चासन् शेष्णं निर्बिबिदे ततः वेदस्तस्मादाप आसन् निरवित्यद वैकुतम् उदात् अबाणश्च
मृत्युलोह भयंकरः हस्तोच्च निर्वृत्येदं बलं प्राप्त्यं ततः सल्सलाटे पादोच्च निर्वृत्येदं हरिस्ताप्त्यं ततो हरिः नाट्यो अस्य निर्वृत्यन्त ताप्यो लोहितम् आभृतं नत्यस्तद समभवन् उदरं निर्वृत्यद षट्पिपासि ततस्यादं समुद्रस्तेदयोरभूत् अदास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रमा जातः बुद्धिर्गिरांपतिः अहंगारस्तदो रुद्रः चित्तं चैत्यस्तदो अभवत् एदेह्यप्युत्थिता देवा नैवास्योत्तापने अशगन्ने पुनराभिविशुः काणि तमुत्तापयितुं वक्रमात् वक्ष्णिर्वाच मुखं भेजे नोददृष्ट तथा विराट् ग्राणेन नासिके वायुः नोददृष्ट तथा विराट् अक्षिणे चक्षुषा आदित्योः नोददृष्ट तथा विराट् श्रोत्रेण कर्णो च दिशः नोददृष्ट तथा विराट् त्वचं रोमभिरोषत्यः नोददृष्ट तथा विराट् रेदसा शिष्टमापस्तु नोददृष्ट तथा विराट् गुदं मृत्युरपानेन नोददृष्ट तथा विराट् हस्ताविन्द्रौ बलेनैव नोददृष्ट तथा विराट् विष्णुगत्यैव चरणः नोददृष्ट तथा विराट् नाडिनत्यो लोहितेन नोददृष्ट तथा विराट् श्रोतृप्यम् उदरं सिन्धुः नोददृष्ट तथा विराट् हृदयं मनसा चन्द्रः नोददृष्ट तथा विराट् बुद्ध्या ब्रह्मापि हृदयं नोददृष्ट तथा विराट् रुद्र अभिमत्या हृदयं नोददृष्ट तथा विराट् चैत्येन हृदयं चैत्यः क्षेत्रज्ञ प्राविशत्यदा विराट तदैव पुरुषः सलिलात् उदतिष्ठत् यदा प्रसुप्तं पुरुषं प्राणेन्द्रिय मनोदयः प्रभवन्ति विना येन नोत्तापयितुं ओजसा तमस्मिन् प्रत्यगात्मानं धियायोः प्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् श्री इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीये स्कन्धे खाबलीये तत्त्वं समाम्नाये षड्विंशोऽध्यायः। श्री नमः श्री नमः गोपिका स्मरण गोविंद गोविंद जय जनकांत स्मरण जय जय राम राम। अथ सप्तविंशोऽध्यायः। श्री भगवानुवाच प्रकृतिस्थापि पुरुषो नाज्यते प्राकृते गुणैः अविकारात् अकर्तृत्वात् निर्गुणत्वात् चलार्कवत् स एष यर्हि प्रकृतेः गुणेषु अविविशज्यते अहंक्रिया विमूढात्मा कर्तास्मित्यभिमन्यते देन संसार पदवीं अवसो अप्यत्य अनिवृतः प्रासंगैः कर्मदोषैः सदसन्मिश्रयोनिषु अत्यभित्यमाने अपि संश्रुतिर्न निवर्तते जायते विषयाणस्य स्वप्ने अनत्तागमो यथा अद एव सनिश्चित्तं प्रसक्तं मनसतां पदीः भक्तियोगने तीव्रेण विरक्त्याच्च दयनयत्वसम यमादिभिर्योगपतिः अप्यसन् सत्यान्वितः मयि भावेन सत्येन मत्कथा श्रवणेन च सर्वभूत समत्वेन निर्वेण अप्रसंगतः ब्रह्मचर्येण मौनेन स्वधर्मेण बलियसा यदृच्छयोपलब्धेन सन्तुष्ट मिदबुङ् मुनिः विवेक्त शरण शान्तः मैत्र करुण आत्मवान् साणुबन्तेच्च देहे अस्मिन् अहुर्वण्ण असदाग्रहं ज्ञानेन दृष्टतत्वेन प्रकृते पुरुषस्यच्च निवृत्तबुद्ध्यवस्थानः दूरीभूतान्य दर्शनः उपलप्त्यात्मनात्मानं चक्षुषेव अर्कम् आत्मदृक् मुक्तलिङ्गं सदा भासम् असदि प्रतिपद्यते सदो बन्धुम् असच्चक्षुः सर्वानुस्फ्यूतमत्वयं यदा जलस्थ आभासः स्थलस्तेन अवदृश्यते स्वाभासेन तदा सूर्यः जलस्तेन दिवि स्थितः एवं त्रिवृत्त अहंगारः बोधेन्द्रिय मनोमयः स्वभाषिर्लक्षितानेन सदाभासेन सत्यदृक् भूतसूक्ष्मेन्द्रिय मनो बुद्ध्यादिष्भिः नित्रया येनेष्वसति यस्तत्र विनित्रो निर्हङ्ग्रियः मन्यमाण सदा आत्मानम् अनष्टो नष्टवन्मृषा नष्टे अहङ्करणे द्रष्टा नष्टवित्त इवातुरः एवं प्रत्यवमृष्यासौ आत्मानं प्रतिपद्यते सा अहंकारस्य द्रव्यस्य यो अवस्थानम् अनुग्रहः देवहृदुर्वाच पुरुषं प्रकृतिब्रह्मन् न विवञ्चति कर्हिचित् अन्योन्यम् अभाषयत्वाश्च नित्यत्वात् अनयोः प्रभो यदा गन्धस्य भूमिश्च न भावो व्यतिरेकतः
अवामरसस्य च यदा तदा बुद्धे परस्य च अहर्तकर्मबन्धो यम पुरुषस्य यदाश्रयः गुणेश सत्सु प्रकृतेः कैवल्यं तेष्वदपदं क्वचित् तत्त्व अवमश्रेण निवृत्तं वयमुल्पणम् अनिवृत्त निमित्तत्वात् पुनः प्रत्यवतिष्ठते। श्री भगवानुवाच अनिमित्त निमित्तेन स्वधर्मेण अमलात्मना तीव्रया मय्य भक्त्या च शतसम्प्रतिया चिरं ज्ञानेन दृष्टतत्त्वेन वैराग्येन वर्यसा तपोयुक्तेन योगेन तीव्रेण आत्मसमाधिना प्रकृति पुरुषस्येह दह्यमाणत्वहर्निशं तिरोपवित्रे सैनकैः अग्निर्योनिरिवारणिः भक्तभः परित्यक्ता दृष्टदोषाच्च नित्यशः नेस्वरस्याशुभं तत्ते स्वे महिम्नि स्थितस्य च यदा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वणत्ववृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते एवं विदिततत्त्वस्य प्रकृतिर्मयमानसं व्यञ्चदनापकुरुत आत्मारामस्य कर्किचित् यदेवं अत्यात्मरतः कालेन बहुजन्मना सर्वत्र जातवैराग्य आब्रह्म भुवनान्मुनिः मद्भक्तप्रतिबुद्धार्थः मत्प्रसादेन भोग्यसा निश्चयसमस्वसंस्थानं कैवल्याकं मदाश्रयं प्राप्नोति हाञ्जसा धीरः स्वदृशान् छिन्न संशयः यद्गत्वा न निवर्तेत योगे लिङ्गात् विनिर्गमे यदा न योगोपच्छिदासु चेदः मायासु चित्तस्य वशज्यते अंग अनन्य हेतुष्वाद ने गति स्यात् आत्यन्तिके यत्र न मृत्युहासः श्री हरे नमः शरण नमः। इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां तृतीय स्कन्धे काबलीयोपाख्याने सप्तविंशत्यः श्री हरे नमः शरण नमः शरण नमः गोपिकार्जुनस्मरण गोविन्द गोविन्द जय जानिकान्तस्मरण जय जय राम राम। अथ अष्टाविंशत्यः श्री भगवानुवाच योगस्य लक्षणं वक्ष्ये सभेजस्य नृपात्मजे मनोयनैव अरुமையான தியான யோகம் சொல்ல போறாரு பகவான் ரூபலாவண்யத்தை வர்ணிக்க போறாரு அருமையா இருக்கும் படிக்கலாம்। अतः अष्टाविंशत्यः श्री भगवानुवाच योगस्य लक्षणं वक्ष्ये सभेजस्य नृपात्मजे मनोयनैव विदनः प्रसन्नं यादित सत्पदं स्वधर्माचरणं शक्त्या विधर्मस्य निवर्तनं दैवालप्तेन सन्तोष आत्मविच्चरणार्चनं राम्यधर्म निवृत्तश्च मोक्षधर्म रदिस्तदा मिदमेत्यादनं सस्वत् विविक्तक्षेम सेवनम् अहिंसा सत्यमस्तेयं यावतत्व परिग्रहः ब्रह्मचर्यं तपस्सौचं स्वाध्याय पुरुषार्चनं मौनं सदा आसनजयः स्थैर्यं स्थैर्यं प्राणजयशनिः प्रत्याहारश्च इन्द्रियाणां विषयान् मनसा हृदि स्वदिष्ण्यानम् एकदेशे मनसा प्राणधारणं वैकुण्ठलीला अभिध्यानं समाधानं तदात्मनः एतिरन्यश्च पदिभिः मनो दृष्टम् असत्पदं बुद्ध्या युञ्चेद शनगैः युतप्राणो ह्यतन्त्रितः शुचौ देशे प्रतिष्ठाप्य विदिचासन आसनं तस्मिन् स्वस्ति समासीन रुचिकाय समप्यसेत् प्राणस्य सोदयन् मार्गं पूर्वकुम्भकरेचकैः प्रतिकूलेन वा चित्तं यदा स्थिरम् अचञ्चलं मनो अचिरात् स्यात् विरजं यदश्वासस्य योगिनः वायुवक्निप्यं यदा लोहं स्मादं त्यजति वै मलं प्राणायामे दहेद्दोषान् धारणाभिश्च किल्बिषान् प्रत्याहारेण संसर्गान् ध्यानेनान् ईश्वरान् गुणान् यदा मनस्पं विरजं योगेन सुसमाहितं काष्ठं भगवद् ध्यायेत् स्वनासाग्र अवलोहनः प्रसन्नवदनां भोजं पद्मगर्भारुणे क्षणं नीलोद्बलदलश्यामं नीलोद्बलदलश्यामं संघचक्रगदाधरं रसत्पङ्कजकिञ्चल्कपीतकौशेयवाससं श्रीवत्सवक्षसं राजत् कौस्तुभामुक्तगन्धरं मत्तत्तिरेव कलया परिदमणमालया हरात्यहारवलय किरीट अङ्गदनूपुरं काञ्जीगुणलसत्श्रोणिं हृदयाम्बोजविष्टरं दर्शनीयतमं शान्तं मनोनयनवर्तनम् अभिच्य दर्शनं शश्वत् सर्वलोक नमस्कृतं सन्तं वयसि कैशोरे भृत्यानुग्रहगादरं कीर्तन्यतीर्थ यशसं पुण्यश्लोक यशस्करं ध्यायद्देवं समक्राङ्गं यावन्नच्यवदे मनः स्थितं रजन्तम् आसीनं शयानं वा गुहाशयं प्रेक्षणीये हिदं ध्यायत् चित्तभावेन चेतसा तस्मिन् लप्तपदं चित्तं सर्व अवयव संस्थितं विलक्ष्यैहित्र संयुज्यात् अंगे भगवदो मुनिः संचिन्तयेत् भगवतश्चरणारविन्दं वज्राङ्कुशत्वज सरोरुह लाञ्छनाट्यम् उत्तुङ्गरक्तविलसन्नः चक्रवाल ज्योत्स्नाभिराहतम् महत् तृतीयान्धकारं यच्चोचनिश्रुत सरित् प्रवरोदकेन
तीर्थेन मुत्नि अधिकृतेन शिव शिवो अभूत् यादुर्मन समलशैल निसृष्ट वज्रम ध्यायश्चिरं भगवतश्चरणारविन्दं जानद्वयं जलजलोचनिका जलन्या लक्ष्म्या अखिलस्य सुरवन्तितया विदादुः ऊर्वनिधाय करबल्लवरोचिषा यत् संलालितं हृदि विभोर अभवस्य गुर्यात् ऊरल् सुवर्ण भुजयोत् अधिशोभमानौ ओजो निधि हदसिका कुसुमावभासु व्यालंबिपीद वरवाससि वर्तमान कांजी कलाप परिरंबि निदंब बिंबम नाभिषदं भुवन कोश गुहोदरस्तं यत्रात्मयोनि दशनाखिल लोकपत्मं व्यूढं हरिण मणिवृषस्तनयोर अमुष्य ध्यायत्वयं दशदहारं मयूक गौरम पक्षो अधिवासं वृषभस्य महाविभूतेः पुंसा मनोनयनं निवृत्तिम् आददानं खंडं च कौस्तुभमणिर अधिभूषणात्तं कुर्यामणस्य अखिललोक नमस्कृतस्य बाहुं च मन्दरगिरेः परिवर्तनेन निर्निक्त बाहु बलयान अधिलोकपालान् संचिन्तय दशशतारम् असह्य तेजः संगं च तत्कर सरोरुह राजहंसं कौमोदिकं भगवतो तयितां स्मरेद तिक्तामरादि पडसोडित कर्तमेन मालां मधुव्रत वरुद गिरोपकुष्टं चैत्यस्य तत्त्वम् अमलं मणिमस्य कण्डे भृत्यानुकम्पित धियेः गृहीतमूर्तेः संचिन्तयेत् भगवतो वदनारविन्दं यत् विस्फुरं मकरकुण्डलवल्कितेन विद्योदिदामल खबोलम् उदारहासं यच्छे निषेधम् अलिभिः परिसेव्यमानं भूत्या स्वया कुटिलगुन्दल वृन्दजुष्टं मीनत्वया आशयम् अधिक्षिपत् अब्जनेत्रं ध्यायन् मनोमयम् अदन्त्रित उल्लसद्भ्रू तस्यावलोकम् अधिकं कृपयादिकोर तापत्रयोपशमनाय निसृष्टमक्ष्णोः स्निग्धस्मितानुगुणितं विपुलप्रसादं ध्यायश्चिरं विपुलभावनया उहायं हासं हरिरवणदाखिल लोक तीव्र शोकाश्वसाकर विशोषणम् अत्युदारं सम्मोहनाय रचितं निजमायुजास्य गृहमण्डलमुनिकृते महरत्वजस्य ध्यानाय नम प्रकसितं बहुलादरोष्ट बासारुणायुधं धनुत्वज कुन्दपङ्क्ति ध्यायस्वदेह कुहरे अपसितस्य विष्णोः भक्त्या आत्रया अर्पितमना न पृथक्तदृक्षेत् राम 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 एवं हरो भगवतिः प्रतिलुप्तभावः भक्त्या द्रवत्रदयम् उत्पलक प्रमोदात् औत्कण्ड्य बाष्पकलया मुहरत्यमानस्तच्चापि चित्तबडिशं क्षणैर्वियुङ्क्ते मुक्ताशयं यर्हि निर्विषयं विरक्तं निर्वाणं रच्यते मनः सहसा यदार्चिः आत्मानमत्र पुरुषो अव्यवधानं येकम् अन्वीक्षते प्रतिनिवृत्त गुणप्रवाहः यो अप्येदया चरमया मनसो निवृत्य तस्मिन् महिम्नि अवसित सुखदुःख बाह्ये तस्मिन् महिम्नि अवसित सुखदुःख बाह्ये हेतत्वम् अप्यसति कर्तरि दुःखयोर्यत् स्वात्मन् विदत्त उपलब्ध परात्मकाष्ठः देहं चदं न चरमस्थितमुत्थितं वा स्थित्वा विपश्यति यदो अत्यकमात्मस्वरूपं दैवादुपेदमतदैव वसादपेदं वासो यदा परिकृतं मदिरामतान्तः देहाभिदैव वशकः कलकर्म यावत् स्वारम्भकं प्रति समीक्षत एव सासुः तं सप्रपञ्चम् अधिरूढ समाधियोगः स्वाप्नं पुनर्न भजते प्रतिबुद्धवस्तुः यदवत्राश्च वित्ताश्च प्रथममर्त्य प्रदीयते अप्यात्मत्वेन अभिमदात् देहादे प्रशस्तता यदोन्मुखात् विस्फुलिङ्गात् धूमात्वापि स्वसम्भवात् अप्यात्मत्वेन अभिमदात् यदाक्तिः पृथक् उन्मुखात् बोधेन्द्रिय अंधकरणात् प्रधानात् जीवसंज्ञितात् आत्मा तथा पृथक् स्रष्टा भगवान् ब्रह्मसंज्ञितः सर्वबोधेश चात्मानं सर्वबोधानि चात्मनि ईक्षेद अनन्य भावेन बोधेष्वेव तथात्मताम् स्वयोनिषि यदा ज्योतिर्येकं नाना प्रदीयते योनिनां गुणवैषम्यात् तदा आत्मप्रकृतौ स्थितः तस्मादिमां स्वां प्रकृतिं दैवं सदात्मिकां दुर्विभाव्यां पराभाव्य स्वरूपेण अवतिष्ठते। श्री हरे नमः। श्री नमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीय स्कन्धे काबिलेय साधनानुष्ठानं नाम 28 अध्यायः। श्री हरे नमः। श्री हरे नमः। श्री हरे नमः। गोविगा जीवनस्मरण गोविंद गोविंद। நல்ல பிராணாயாம பயிற்சி, மூச்சு அடங்குது, அப்படியே மூச்சு கண்ட்ரோல் பண்ண பிராணாயாம பயிற்சி இது. என்னமோ பகவான் படிக்க வச்சுக்கிறோம். ஒரே மூச்சுல படிக்கணும்னா ரொம்ப கஷ்டம் இல்லையா? கொஞ்சம் பொறுமையெல்லாம் படிக்கணும். அதே ஃபாஸ்டா வந்துடுது, ஃப்ளோவில் அப்படியே ஃபாஸ்டா வந்துடுது. பொறுமையாக தான் படிக்கணும்னு பார்க்குறேன், பொறுமையாக படிக்க முடியல. சரி,
அதே குணத்தின்சத்தியாய அருமையான தியான யோகம். அதே குணத்தின்சத்தியாய தேவகுருவாச்ச லக்ஷணம் மகதாதீனாம் பிரகிருதி புருஷஸ்ய ஸ்வரூபம் லக்ஷ்யதே ஆமிஷாம் ஏன தத் பாரமாத்மிகம் यदा सांख्येषु कथितम यन्मूलं तत्प्रचक्षते भक्ति योगस्य मे मार्गं ब्रूहि विस्तरस प्रभो निरागो येन पुरुषः भगवन् सर्वतो भवेत् आचक्ष्व जीवलोकस्य विविधा मम संस्कृतिः कालस्य स्वरूपस्य परेशं च परस्य दे स्वरूपं पद कुर्वन्ति यथेदोः कुशलं जनाः लोकस्य मिथ्याभिमदे आचक्षुष मिथ्याभिमदे आचक्षुष चिरं प्रसुप्तस्य तमस्यानाश्रये शांतस्य कर्मसु अनिवित्तया दिया त्वम् आविरासि किल योग भास्करः तैत्रवाच इति मातृभाषा लक्षणं प्रज्ञन्त्य महामुनिः आविभाष्य गुरुश्रेष्ठ प्रीतस्तं करुणात्वितः श्रीभगवानुवाच भक्तियोगो बहुविधः मार्गर्भामिनि भाव्यते स्वभावगुणमार्गेण पुंसां भावविभिद्यते अभिसन्ताय यो हिंसां तम्बं मात्सर्यमेव वा संरम्भे भिन्नतृग्भावं मयि कुर्यात् स तामसः विषयान् अभिसन्ताय यश ऐश्वर्यमेव वा आचर्यात् आचर्यत्यो मां तदग्भावसा राजसः कर्मनिर्हारमुद्देश्य परस्मिन् वा तदर्पणं यजत्यष्टव्यम् इति वा पृथग्भावस्य सात्विकः यजत्यष्टव्यम् इति वा पृथग्भावः स सात्विकः मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशयः मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशये मनोगतिरविच्छिन्ना यदा गङ्गाम्बसो अम्बुदौ लक्षणं भक्तियोगस्य निर्गुणस्य सुधाहृदम् अहेदुगी अव्यवहिता या भक्ति पुरुषोत्तमे या भक्ति पुरुषोत्तमे सालोक्य षष्ठी सामीप्य स्वारूप्यैकत्वम् अप्युत दीयमानं ऐकत्वम् अप्युत सालोक्य षष्ठी सामीप्य स्वारूप्यैकत्वम् अप्युत दीयमानं न गृह्णन्ति विना मत्सेवनं जनाः स एव भक्तियोगाख्य आत्यन्तिक उदाहृतः येन अधिव्रज्य त्रिगुणम् मद्भावयो उपपद्यते मद्भावा यो उपपद्यते निषेविदेन अनिमित्तेन स्वधर्मेण महेश क्रियायोगेन सस्तेन नादिहंसेन नित्यसः मध्यष्टदर्शनस्पर्श भोजस्तुति अभिवन्तनैः भूदेशमद्भावणया सत्त्वेन असङ्गमेन च महदं बहुमानेन दीनानाम् अनुकम्पया मैत्र्या शैवात्मतुल्येषु यमेन नियमेन च आध्यात्मिक अनुश्रवणान् नाम संकीर्तनाश्च मे आद्यवेन आद्यसङ्गेन यथङ्क्रिया तथा मद्धर्मणो पुनर्यदेहि परिसंसुप्त आशयः पुरुषस्य अंजसा आप्येति शुद्धमात्रगुणं हिमां यदा बाधरतो घ्राणम् आवङ्क्ते गन्ध आशयात् एवं यो हरदं चेतः आत्मानम् अभिकारी यत् अहं सर्वेषु बोधेषु बोधात्मा अवस्थितः सदा तम अवज्ञाय मां मत्यः कुरुते अच्छा विडम्बनं यो मां सर्वेषु बोधेषु सन्तमात्मानम् ईश्वरं हित्वार्चं भजते मौढ्यात् भस्मन्येव जुहोति सः त्रिषद परः ये मां मानिनो भिन्नदर्शिनः बोधेषु बद्धवैरस्य न मनः शान्तिमुच्यते अहमुच्चावचैद्रव्यः क्रियोत्पन्नयानके नैव दृश्याच्युतो अच्छायाम बोधक्राम अवमानिनः आच्छादौ अच्छयत्रावत् ईश्वरं मां स्वकर्मकृत् यावन्न वेद स्वहृदि सर्वभूतेषु अवस्थितम् आत्मनश्च परस्यापि यः करोद्य अन्तरोदरं तस्य भिन्नतृषः मृत्युर्विदते वयमुल्पणम् आदमां सर्वभूतेषु बोधात्मानं कृतालयम् अर्ह्येत् दानमानाप्यां मैत्र्या अभिन्नेन चक्षुषा जीवश्रेष्ठा ह्यजीवानां जीवश्रेष्ठा हि अजीवानां तद प्राणभृत शुभे तद सजित्ता प्रवरा तदश्चेन्द्रियवृत्तयः तत्रापि स्पर्शवेदिभ्यः प्रवरा रसवेदिनः देभ्यो गन्धविदश्रेष्ठाः तद शब्दविदो वराः रूपभेदविदस्तत्र ततश्चोभयदोदतः तेषां बहवदा श्रेष्ठाः तेषां बहुपदा श्रेष्ठाः चतुष्पादस्तदोत्पिपात् तदो वर्णाश्च चत्वारस्तेषां ब्राह्मणम् उत्तमः ब्राह्मणेष्वभिर्वेदज्ञः स्यर्थज्ञो अप्यधिकस्ततः अर्थज्ञात् संशयच्चेत्ता ततः स्वयं स्वकर्मकृते भक्तसङ्गस्तदो भूयान् अदुक्ता धर्ममात्मनः तस्मय्यर्पिता शेष क्रियार्थात्मा निरन्तरः मय्यर्पितात्मनः पुंसः मयि संयस्तकर्मणः न पश्यामि परं बोधम् अहर्तुः समदर्शनात् मनसैदानि बोधानि प्रणमेत् बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तियोगश्च योगश्च
मया मानवजितीरितः ययोर्येकतरेणैव पुरुषं व्रजेत् एतद् भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानं पुरुषं दैवं कर्म विचेषितं रूपभेदास्पदं दिव्यं काल इत्यभिधीयते बोधानं महदादीनां यतो भिन्नतृषां वयं यो अन्धप्रविश्य बोधानिः अत्यखिलाशयः स विष्माख्यो अधियज्ञो असुभ काल कलयदां प्रभुः न चास्य कश्चित् दैदो न द्वेष्यो न च बान्धवः आविशत्य अप्रमत्तो असो प्रमत्तं जनमन्त कृते यद्भयात् बाधिबाधो यम सूर्यस्तवदि यद्भयात् वर्षदे देवो बहनो मा बाधि यद्भयात् यत्वनस्पतयो भीतः लदाश्च औषधिभिः सह शेषे काले अभिकृष्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो वेद सर्वज्यो उदिर्यतः भक्तिदन्ते सगिरिभिः भूर्न मज्जति यद्भयात् अभो तथादि स्वसतां पदं यन्नियमादतः लोकं स्वदेहं दनुते महान् शब्दभिः आवृतं गुणाभिमानिनो देवः सर्गादिष्पस्य यद्भयात् वर्तन्ते अनियुगं येषां वस वेदचराचरं यो अनन्तो अन्धकरः कालः अनादिकृतव्ययः जलं जनने जनयन् मार्गेण मृत्युनान्तकम् श्री हरे नमः श्री नमः गोविंद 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 पादत्रिंशद्यः कपिलवाच तस्य जनो नूनं नायं वेदोर्विक्रमं काल्यमानाभिबालिनः वायोरिव गणावलिः यमत्तमुपवादत्ते दुःखेन सुखहेतवे तं दुनोति भगवान् पुमान् शोचति यत्कृते यत् अध्रुवस्य देहस्य साणुपन्त्रस्य दुर्मतिः ध्रुवाणि मन्यते मोहात् गृहक्षेत्रवसूनि च चन्द्रवैभव एतस्मिन् यां योनिम् अनुव्रजेत् तस्यां स लभते निर्वृतिन्न विरज्यते नरकस्थोऽपि देहं वै न पुमांस् त्यक्तुमिच्छति आरोग्यं निर्वृत सत्यं देवमाया विमोहितः आत्मजाया सुधाकार पशुद्रविणबन्धुषु विरुडं मूढहृदय आत्मानं बहुमन्यते सन्दह्यमान सर्वाङ्ग येषाम् उत्पहणादिना तदत्यविरदं मूढः दुरितानि दुराशयः आक्षिप्तात्मेन्द्रियस्त्रीणाम् असदीनां च मायया रहोरचितया आलाभिः शिशुनाम कलभाषिणां गृहेषु कूढधर्मेषु दुःखतन्त्रेषु आतन्त्रितः कुर्वन् दुःख प्रदीकारं सुगमन् मन्यते गृहे सुगमन् मन्यते गृहे अर्थिराबाधिते गुर्व्याम हिंसयेतस्ततश्च दान् उष्णादि येषां पोषेण शेषभुक्यात्यतस्वयं वार्तायां लुप्यमाणायाम् आरब्धायां पुनः लोपापि भूतनिस्सत्त्वः परात्ते कुरुते स्पृहां कुटुम्बवर्णाकल्पो मन्दवाक्यवृदत्यमः श्रिया विहीन कृपणः ध्यायन् स्वसिति मूढतिः एव स्ववर्णात् कल्पं तत्कलत्रातयस्तदा नात्रयन्ते यदा पूर्वं कीनाशा इव गोचरम् तत्र पजात निर्वेदः प्रियमाणः स्वयं प्रतः जर्योपात्तवैरिप्यो मरणाभिमुखो गृहे अस्ते अवमुद्योपन्यस्तम गृहपाल इवाहरन् आमया प्रदीप्ता अग्निः अल्पाहार अल्पचेष्टितः वायुनत्क्रमदोत्तारः कवसंवृत्तगणाडिकः हासश्वासकृतायासे कण्ठे खण्डे घुरघुरायते शयानपरिशोचद्भिः परिवेदस्वपन्तभिः वाच्यमाणोऽपि न ब्रूते कालभाषवसंगतः एवं कुटुम्बवर्णः राम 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 वाच्यमानो अभिन ब्रूते कालभाषवसंगतः एवं कुटुम्बवर्णे व्यापृतात्मा अजितेन्द्रियः म्रियते रजतां स्वाणम् उर्वेदन यास्तदीः यमदूतौ तथा प्राप्तौ भीमौ सर्वशिक्षणौ स दृष्ट्वा त्रस्तहृदयः सकुल्मूत्रं विमुञ्चति यादनादेह आवृत्य आशीर्बत्वा गले फलात् नैदतीर्कमत्मानं दण्ड्यं राजपडायता तयोर्निर्भिन्न हृदयः गर्जने जादवे वधुः पदे स्वभिर्भक्ष्यमाण आर्तो अगम स्वम अनुस्मरन् शत्रुपरिदो अर्कदवा अनलानिलैः सन्तप्यमाण पदि तप्तवालुके क्षण पृष्ठे कषयाच्च दाडितश्चलत्यसक्तोऽपि निराश्रम उदके तत्र पदशान्तः मोचेद पुनरुत्थितः पदा पापी यसा नीतस्तपसा
यम साधनम योजनानं सहस्राणि नवतिं न पचात्मनः त्रिभिर्मुहूर्ते द्वाप्यं वा नीद प्राप्नोति यातनाः आदीपनं स्वगात्राणं वेष्टयित्वा उन्मुखादिभिः आत्ममांसादनं क्वापि स्वकृत्तम परदो अविवा जीवदश्चान्त्राप्युत्तरः स्वकृत यमसाधने सप्रवृच्छिक दंशात्यैः दशद्भिश्च आत्मवैशसं चिन्तनं च अवयवसः कचादिप्यो विदापनं पादनं गिरिशृङ्गेभ्यः रोदनं चाम्बुकत्तयोः यस्तामिश्र अन्धतामिश्र रौरवात्यश्च चातनः भुक्ते नरोबालारिवः इद संज्ञनिर्मितः अत्रैव नरकस्वर्ग इरिद्माद प्रचक्षते या यातना वै नारक्यस्ता इहाप्युपलक्षिताः एवं कुटुम्बं विप्राण उदरम्बर एव वा विसृज्येहो वयं प्रेत्य मुङ्क्ते तत्फलमीदृशम् एक प्रपद्यते त्वान्तम हित्वेदम स्वकर्म स्वकलेवरम कुशलेदर पादेयो उदद्रोहेण यत् वृदम दैवेन आसादितं तस्य समणं निरयपमान भुङ्क्ते कुटुम्बपोषस्य कृतवित्त इवातुरः केवलेन ह्यधर्मेण कुटुम्बपरणोत्सुकः यादिजीव अन्धतामिश्रं चरमं तमसपदम् अधस्तनरलोकस्य यावदिर्यातनादयः क्रमशः समणक्रम्य पुनरत्राव्रजच्छुचिः श्री हरे नमः शरण नमः कविगा जमस्मन गोविंद गोविंद गर्भवास दुःखದ ಬಗ್ಗೆ சொல்ல போறாரு வந்து अदेकत्रिंशद्यः श्रीभगवानुवाच कर्मण दैव नेत्रेण जन्तुर्देहोपपत्तये स्त्रिया प्रविष्ट उदरं पुंसरेद गणाश्रयः कलनं त्वेक रात्रेण पञ्चरात्रेण बुत्पदम् असाखेन तु कर्कन्तुः पेशयन्तं द्वा ततः परम मासेन तु शिरोत्वाप्यं बाह्वङ्ग्रियात् अंगविग्रहः नहुलोम अस्ति स चर्माणि लिंगोच्छित्तोद्भव स्त्रीभिः चतुर्वेद अथवा सप्त पंचभिः शत्रुद्भवः षड्भिर्जरायुना विदः कुक्ष गम्यति दक्षिणे माधुजक्ता अन्नपानात्यैः एतत्तादुर् असम्मदे सेदे विन्मत्रयोर्कर्ते स जन्तु संभवे रविभिः सदा सर्वाङ्गः सौकुमार्यात् प्रदक्षिणम् मोक्षमाप्नोति उरुक्लेशः तत्रत्यैः श्रुतिर्मुहुः खडुदीक्ष्णोष्ण लवण वृक्षाम्लादिभिरुल्पणैः मातृभक्तिरुपस्पृष्टः सर्वाङ्गोत्थित वेदनः उल्पेन समृतस्तस्मिन् आन्ध्रैश्च बहिरावृतः आस्ते कृत्वा शिरभुक्नपृष्ठ शिरोधरः अकल्पस्वाङ्गचेष्टायां सकुन्त इव पञ्चरे तत्र लब्धस्मृति दैवात् कर्म जन्म सदोद्भवं स्मरन्तीर्कमनुश्वासं सर्व किं नाम वर्तते आरभ्य शब्दमान् मासाल् लब्धबोधो अविवेपितः नैगत्रास्ते सूदिवादिः विष्टाभूरिव सोदरः नादमान ऋषिर्भेदः शब्दपत्रिः कृताञ्जलिः स्तुविदं विक्लवया वाचा येनोदरे अर्भिदः जन्द्रुवाच दस्योपसन्नम् अविदं जगदच्चित् जन्द्रुवाच दस्योपसन्नम् अविदं जगदिच्छयात् आत् नानाधनुर्भुवि चरणरविन्तं सोऽहं व्रजामि शरणं यहुदो भयं मे येने तृषि गतिरदर्श्य असदो अणुरूपा यस्तत्र पत्त इव कर्मभिरावृतात्मा भूतेन्द्रयाशयमयीम् अवलम्प्य मायाम् आस्ते विशत्तम् अविकारम् अखण्डबोधम् आदप्यमाण हृदये अवसिदं नमामि य पञ्चबोधरचिते रहित शरीरे श्चन्नो यजन्त्रिय गुणात् चिदात्मको अहं येना विकुण्ठ महिमानम् ऋषिं तमेन वन्ते परं प्रकृतिपुरुषयोः पुमांसम् जन्माययोर्गुणकर्म निबन्धने अस्मिन् सांसारिके पदिचरं तत् अविषमेन नष्टस्पृतिः प्रणरियम प्रप्रणीतलोहम युक्त्या कया महदनुग्रहमन्तरेण ज्ञानं यदेतत् अदात् कथमस्प सदेव स्त्रैकालिकम स्थिरशरेषु अनुवर्तितांसः तं जीवकर्म पदवीम् अनुवर्तमानस्तापत्रयोपशमनाय वयं भजेम देह्यन्य देह विवरे
देहि देहि अन्य देह विपरे जठराग्निना सुखे भिन्मुत्र कोप पतितं पुरुष दत्त देह इच्छन निधो विपसितम गणगन स्पमासान् निर्वास्यते कृपणदीर् बहवन् गदानो येन तृषिम गदिमसौ दशमास्क्य ईश संक्राकित पुरतयेन भवतृषेण स्वेनैव दुष्यतु कृतेन च दीननाथः को नाम तत्पदिग्नाञ्चलिम् अस्य कुर्यात् पश्यत्ययं दृशणया ननो शब्दकर्तृः शारीरके तम अशरीर्य अपर शारीरके तम अशरीर्य अपरस्पदेः यशश्रया आसम तमहं पुरुषं पुराणं पश्य बहिर्हृदि च चैत्यमेव प्रदीतम् सोऽहं वसन्नपि विभो बहुदुःखवासम गर्भान्न निर्जिघमिषे बहिरन्धकूपे यत्रोपयादम् उपसर्पति देवमाया नित्यामधिर्यतन संस्कृति चक्रमेदत् तस्मादहं विगतविक्लव उत्तरेष्य आत्मानमासु तमसः स्वर्धा आत्मनैव भूयो यदा वसनमेदत् अनेकरन्त्रं मामे भविष्यत् उपसादित विष्णुपादाः मामे भविष्यत् तस्मादहं विगतविक्लव उत्तरेष्य आत्मानमासु तमसः सुहृदा आत्मनैव भूयो यदा वसनमेदत् अनेकरन्त्रं मामे भविष्यत् उपसादित विष्णुपादः कपिल उवाच एवं कृतमधिर्गर्भे असमास्क्य स्तुवन् ऋषिः सत्यक्षिपत्य अवाचीनं प्रसुत्यै सूदिमार्दः ध्यानावसष्ट सहसा कृत्वा वाक् शिरादरः विनिष्टामदि कृच्छणः निरुश्वासो हतस्मृतिः पतितो भुव्यसुमुत्रे इष्टाबोरिव चेष्टते योरो यदि गदेर्ज्ञाने विपरीतं गतिं गतः परच्छन्दं न प्रदुषा पश्यमाणो जनेन सह अणविप्रेतमापन्नः प्रत्याख्यातुम् अनीश्वरः सायुधो असुचिर्पर्यङ्के जन्तुः स्वेदज सायुध असुचिर्पर्यङ्के जन्तु स्वेदज दूषिते नेशकण्डु यने अङ्गानाम् आसुनोत्तानचेष्टने तुदन्त्यामत्वचं दंसा मशका मद्गुणादयः उदन्तं विहदज्ञानं क्रमयः क्रमिकं यदा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलप्त अभिप्सितो अज्ञानात् इत्तमन्युः अलप्त अभिप्सितो अज्ञानात् अलप्त अभिप्सुत अज्ञानादित्य मन्युः सुचार्पितः सहदेहेन मानेन वर्तमानेन मन्यना करोति विग्रहं कामिष्वन्ताय चात्मनः बोधे पञ्चभिरारब्धः देहे देह्याबुधो असकृत् अहममित्य असद्ग्राहः करोति कुमुदिर्मदिं तदर्थं कुरुते कर्म यद्वत्तो याति संस्कृतिं यो अणियादि तदत्क्लेशम् अविद्य कर्मपन्तरः यत्यसद्भिः परिपुनः शिष्णोदर कृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धि श्रीर्हरिर्यश क्षमा समोदमस्भवश्चेदि यत्सङ्गाति यदि संशयं तेषा शान्तेषु मूढेषु खण्डितात्मसु असाधुषु खण्डितात्मसु असाधुषु संगम न कुर्यात् शोच्येषु योषितक्रीडा मृगेषु च न तदास्य भवेन्मोह बन्धश्चान्यप्रसङ्गतः योषित् संगात् यदा पुंसो यदा तत्सङ्गिसङ्गतः प्रजापति स्वां दुहितरं दृष्ट्वा तत्रोपदर्शितः पुरोहितबोधं स्व अन्वदावत् वृक्षरूपी हतत्रपः तत्सृष्टसृष्टेषु कोन् अखण्डितदी पुमान् ऋषिं नारायणं हृदे योषिन्मय्यः माय्या कोन् नु अखण्डितदीः पुमान् ऋषिं नारायणं हृदे योषिन्मय्यः माय्या बलमे पश्य मायाः श्रीमय्या जयनो दिशां या करोति पथक्रान्तन भ्रूविजृम्भेण केवलं संगम न कुर्यात् प्रमदा सुजात् योगस्य पारं परमारुरुक्षो मत्सेवय प्रतिरत्तात्मलाभः वदन्ति या निरयद्वारमस्यं योपयादि शनिर्माया योषिद्देव विनिर्मिता तामीक्षितात्मनो नित्यं तृणिः कूपम् इवावृतं या मन्यते पदिं मोहन् मन्मायां मृषं मोहन मन्मायां वृषभायदिं
मोहान् मन्माया अमृषभागितिं से श्री संगतः प्राप्तो वित्तापत्य गृहप्रथम तामात्मानो विजानीयात् पत्य गृहात्मकं दैवोपसादितं नृत्यं मृगयोर् गायनं यदा देहेन जीवबोधेन लोकम् अणुव्रजन् वञ्चाणयेव कर्माणि करोत्यभिरतं पुमान् जीवो ह्यस्य अणुगो देहो बोधेन्द्रियमनोमयः तन्निरोध अस्य मरणम् आविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्यक्षाय ओक्यदा स यदा तत्पञ्चत्वम् अहम् आणात् उत्पत्तिर्द्रव्यदर्शनं यदाक्ष्ण द्रव्य अवयव दर्शनायोग्यता यदा तदैव चक्षुषो दृष्टत्वा योग्यता अनयोः तस्मान्न कार्य संद्रासो न कार्बण्यं न संभ्रमः वत्वा जैव कतिं धीरः मुक्तसङ्गचरेदिह सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया माया विरचिते लोके चरण्यस्य कलेवरं श्री हरे नमः श्री नमः गोविंद गोविंद இந்த அத்தியாயத்தோட இல்லை இன்னொரு அத்தியாயம் இருக்கு. ஸ்ரீ ஹரே நம சரண் நம அபிகாஜிமஸ்மன் கோவிந்த கோவிந்த 31வது அத்தியாயம் 32வது அத்தியாயம் பாராயணம் பண்றப்போ அதத்வாதிம்சத்தியः கபிலவாச்ச அதயோ गृहमेदीयान् धर्मान् एव वसन् गृहे कामर्थं च धर्मान् अस्मान् भूय विभक्ति दाने स च भगवद्धर्मात् काममूढ परामुखः यजते कृतिभिर्देवान् पुत्रं च सत्त्वयान्वितः सत्तत्वया आक्रन्दमदिः पुत्रदेव वरद पुमान् गत्वा चान्द्रमसं लोकं स्वमुपः पुनरेष्यति यदा चाहीन्द्रसय्याजमसेदः अनन्तासनो हरिः तदा लोकालयं यान्ति एते गृहमेदिनां ये स्वधर्मान् दुष्यन्ति धीराः कामार्थहेतवे नित्सङ्गन्यस्तकर्माणः प्रशान्तसुतचेतसः निवृत्ति धर्मनिरता निर्ममा निरहङ्कृताः सधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारणे ते यान्ति पुरुषं विश्वतोमुखं परावरेशं प्रकृतिम् अस्योत्पत्त्यन्तभावनं त्रिपरार्थ अवसाने यः प्रलयो ब्रह्मणस्तुते तावत् अत्यासते लोकं परस्य परचिन्तकाः श्माम्बो अनलानिल वियन मणयन्त्रियात् भूतादिभिः परिवृतं प्रतिसञ्जिहीषुः अव्यकृतं विशदिगर्हि गुणत्रयात्मा कालं पराख्यम् अनुभूय परस्वयंभुः एवं परेत्य भगवन्तम् अनुप्रविष्ट ये योगिनो जिदमरुन्मनसो विरागः तेनैव साकममृतं पुरुषं पुराणं ब्रह्म प्रधानम् उपयान्ति अहदाभिमानाः अदृतं सर्वबोधानं तत्त्वेषु कदालयम् सुदानुभावं शरणम प्रजा अभावेन पामिनी आत्यस्तरचराणां यो वेदकर्त्वा सहर्षिभिः योगेश्वरः कुमारत्यः सिद्धिर्योग प्रवर्तकैः वेददृष्ट्या अभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभं स संश्रुत्य पुनः कालिनेश्वरमूर्तिना यादे गुणव्यतिकरे यदा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ठ्यं च दे अपि धर्मविनिर्मितं विषयव्य पुनरायान्ति पुनव्यतिकरे सति ये विकासक्तमनसः कर्मसु सत्त्विकान्वितः कुर्वन्त्यः प्रतिषिद्धानि नित्याञ्जवि च कृष्णसः अजसा कुण्ठमनसः कामात्मानो अजितेन्द्रियाः पितरं यजन्त्य अनुदिनं गृहेष्व अभितराशयाः त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कदायं कदयोरुविक्रमस्य मधुत्वशः नूनं दैवेन विहदा ये च अच्युत कदा सुधाम यत्वा शृण्वन्ति असत्कादाः पुरुषमिव विद्भुजः दक्षिणेन परां यम्न पितृलोकं विजन्ति ते दक्षिणेन पदां यम्नः पितृलोकं व्रजन्ति ते प्रजामनो प्रजायन्ते श्मशानान्तक्रियाकृतः अधस्तक्षेण सुकृताः पुनर्लोकमिमं सदि वदन्ति वर्षा देवैः सत्यविप्रंसितो द्वयाः तस्मात् त्वं सर्वभावेन भजस्व परमेश्वरं तद्गुणाशय्या भक्त्या भजनीयं पदाम्बुजं वासुदेवे भगवति भक्तियोग प्रयोजितः वासुदेव भगवति भक्तियोग प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद् ब्रह्मदर्शनं यदास्य विचित्तमर्थेषु समेषु इन्द्रियवृत्तिभिः न विकृष्णादिवैषम्यं प्रियम् अप्रियम् इत्युत स तदैव आत्मानं संगं समदर्शनं हेयोपादेय रहितम् आरूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वर पुमान् ऋष्यादिभिः पृथक्भाविः भगवान्
ईयते एतावनेव योगेन समग्रेणेह योगिनः युज्यते अभिपदो ह्यर्थो यत् असङ्गस्तु कृष्णसः यदसङ्गस्तु कृष्णसः ज्ञानमेकं पराचीने इन्द्रिय ब्रह्म निर्गुणम् अवपात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणा यदा महान् अहं रूप श्रीवृत्त पंचविध स्मराट् एकादश विधस्तस्य वपुरण्डं जगत्यतः एतत् सत्या भक्त्या योगाभ्यासेन नित्यशः समाहितात्मनित्सङ्गो विरक्त्या परिपश्यति इत्येतत् कथितं गुर्भिः ज्ञानं तत् ब्रह्मदर्शनं येन न बुध्यते तत्त्वं प्रकृते पुरुषस्य च ज्ञानयोगश्च पन्निष्ठो निर्गुण्य भक्तिलक्षणः तयोरप्येक एवार्थः भगवच्छब्दलक्षणः यदेन त्रयः पृथक्त्वारिः अर्थो बहुगुणाश्रयः एको नानेयते तत्त्वत् भगवान् शास्त्रवर्त्मभिः क्रियया कृतिभिर्दानैः तपस्वाध्यायं वर्षणैः आत्मेन्द्रिय जयेनापि संन्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेण उभयचिह्नेन यः प्रकृति निवृत्तिमान् आत्मतत्त्व अवबोधेन वैराग्येन दृढेन च ईयते भगवान्येभिः सगुणो निर्गुणस्वदृक् प्रावोच्यं भक्तियोगस्य स्वरूपं ते चतुर्विधम् आलस्य च व्यक्तगतेः यो अन्तर्धावति जन्तुषु जीवस्य संस्कृतिर्बह्वीः आवित्य निर्मितः यास्याङ्ग प्रविशन् आत्मा न वेद गतिमात्मनः नैतत्कलायो उपदिशेन्न अभिनिधाय नैतत्कलाय उपदेशेन न अभिनिधाय कर्हिचित् न सप्ताय न भिन्नाय नैव धर्मध्वजाय च न लोलुपाय उपदेशेन न गृहारूढचेतसे न अभक्ताय च मे जादु न मद्भक्तत्विषामपि सत्यदानाय भक्ताय विनीताय अनसूयवे मोदेषु कृतमैत्राय शुश्रूषा अभिरदाय च बहिर्जात विराहाय शान्तचित्ताय तीयदाम निर्मत्सराय शुचये यस्याहं संप्रयः यैदम शृणुयात्तम्ब सत्यया पुरुष सुकृत् यो भावितत्ते मच्चित्तः स ह्येदि पदवीं च मे यो भावितत्ते मच्चित्तः स ह्येदि पदवीं च मे स ह्येदि पदवीं च यैदम शृणुयात्तम्ब सत्यया पुरुष सकृत् यो भावितत्ते मच्चित्तः स ह्येदि पदवीं च मे इति श्रीमद्भागवते महापुराणे परमहंससंहितायां तृतीय स्कन्धे कापिलेये द्वादशाध्यायः गोविन्द இந்த அத்தியாயத்தோட பூர்த்தியாவது 33வது அத்தியாயத்தோட பூர்த்தியாவது 3ஆம் ஸ்கந்தமும் பூர்த்தியாவது கபில உபதேசமும் பூர்த்தியாவது कपिल उपाख्यानम पूर्त्यावत् अथ त्रयोत्रिंशाध्यायः मैत्रेयवाच एवं समझे कपिलस्य वचो जनित्री सागरतमस्य इदा कलते बहुधिः यशस्तमोह पडल तम अभिप्रणम्य दुष्टावतत्व विषयांगित सिद्धिभूमिं देवहृद्वाच अदाप्यजो अंधसरले शयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सतशेषबीजं तथ्यो स्वयं यज्जडराब्जजातः स एव विश्वस्य भवान् वितत्ते गुणप्रवाहेन विभक्तवीर्यः सर्गात्यनीहो अविदता अभिसन्धिः आत्मेश्वरो आदर्क्य सहस्रशक्तिः सत्त्वं मृदो मे जडरेण नाद कथं न यस्योदर एतदासीत् विश्वं जुगान्ते वडपत्र एकः सेदस्मै मायाशिशुरङ्घ्रिबाणः त्वं देहतन्द्रः प्रसमायं पाप्मनां निदेशपाजं च विभो विभूतये यदा अपदारास्तव सुहरादयस्तथाप्य तदायमप्यात्मपदोपलप्तये यन्नामधेय श्रवणानुकीर्तनात् यत्प्रह्वणात् यत्स्मरणात् अपि क्वचित् यन्नामधेय श्रवणानुकीर्तनात् यत्प्रह्वणात् यत्स्मरणात् अपि क्वचित् यन्नामधेय श्रवणानुकीर्तनात् यत्प्रह्वणात् यत्स्मरणात् अपि क्वचित् स्वादोऽपि सत्यः श्रवणाय कल्पते कुतः पुनस्ते भगवन्नुदर्शनात् अहोपतस्वपचो अधोकरीयान् यज्जिह्वाग्रे वर्तते नामतुभ्यं राम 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 अहोपतस्वपचो अधोकरीयान् यज्जिह्वाग्रे वर्तते नामतुभ्यं ते पुस्तपस्ते जिहुः सस्नुराद्या ब्रह्माणोचर नाम गृह्णन्ति ये ते तन्त्वामहं ब्रह्म परमं पुमांसं प्रत्यक्षो तस्य आत्मनि संविभाव्यं स्मरेति सत्त्वस्त गुणप्रवाहं
वंदे विष्णुं कपिलं वेदगर्भं यद्वाच एडिदो भगवान् एवं कपिलाख्य परपुमान् वाचा विक्लवयेत्याह मातरं मातृवत्सलः वाचा विक्लवये इत्याह वाचा विक्लवये इत्याह मातरं मातृवत्सलः कपिलवाच मार्गेण अनेन मातस्ते सुसेव्येन उदितेन मे आस्तिन परं कष्टम् अचिरात् अवरोत्स्यसि शतत् स्वेदन्मदं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन माम् अभवं याया मृत्युमुच्यन्त्य आदत्पितः यद्वाच इति प्रदस्य भगवान् सदिमं कामात्मनो गतिं स्वमात्र ब्रह्मवादिन्यः कपिलो अनुमदो ययुः स चापि तनयोक्तेन योगादेशेन योगयुक्ते तस्मिन् आश्रम आवीडः सरस्वत्या समाहिताः आविक्ष्णा अवगाह कविशान्य जडिराण कुडिराडखान्य आत्मानं च उक्तदवसा विप्रति चीर्णं कृशं प्रजापते कर्तमस्त्य दभो योग विचुम्बितं स्वगार्हस्थ्यम् अनुपम्यं प्रात्य वैमानिकैरपि वयप्रणवा शय्यातान्तरूपपरिच्छदः आसनानि च हैमानिः सुस्पर्शकरणानि च स्वच्छस्फटिककुट्येषु महामार्गदेषु च रत्नप्रतिभा भावान्ति रणरत्नसंयुधाः बृहोद्यानं कुसुमतिः रम्यम बह्वमरद्रुमैः भुजद्विहङ्गमिदनं गायन्मत्तमधुव्रतं यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्याम् उत्पलकन्दिन्यां कर्तमेनो उपलालितं यत्वा तदित्सितं तमम् अखण्डलयोषितं किञ्चित् चकार वदनं पुत्रविश्लेषणातुरा वनं प्रव्रजते प्रत्यवद्य विरहातुरा वनं प्रव्रजते पत्यौ अपत्य विरहातुरा जातु तत्त्वाप्यगुण्नष्टे वत्से गौरीवत्सला तमेव ध्यायति देवम् अपत्यं कपिलं हरिं बभुव अचिरतो वत्सः निस्पृहा तादृशे गृहे ध्यायति भगवद्रूपं यदा ध्यानगोचरं सत प्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैराग्येन बलियसा युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेदना विशुद्धेन तदा आत्मना विस्फुटमुखं स्वानुभूत्या तिरोबोधं मायागुणविशेषणं ब्रह्मण्यवस्थितमधित् भगवत्यात्मसंशये निवृत्तिजीवपत्तित्वात् क्षीणक्लेशः आप्तनिर्वृतिः नित्यारूढ समाधित्वात् परावृत्त गुणभ्रमा नित्यारूढ़ समाधित्वात् परावृत्त गुणप्रमा न सस्मार तदा आत्मानं स्वप्ने दृष्टं विभोत्थितः तद्देह परतपोषो अप्यकृश्चात्य संभवात् अवो मणिरवच्छन्नः सदोम इव पावकः तद्देह परतपोषो अप्यकृश्चात्य संभवात् अवो मणिरवच्छन्नः सदोम इव पावकः स्वाङ्गं दवो योगमयं मुक्तकेशं कदाम्बरं दैवगुप्तं न बुबुधिः वासुदेव प्रविष्टदीः एवं स कपिलोक्तेन मार्गेण अचरत परम आत्मानं ब्रह्मनिर्वाणं भगवन्तम् अवापः तद्विरासित् पुण्यतमं क्षेत्रं त्रैलोक्यविश्वदं नाम्ना सिद्धपदं यत्र सा संसिद्धिम् उपेयुषि तस्यास्तत् योगविदुतं मर्त्यम् अभुत्सरित् स्वदसं प्रबला सौम्य सिद्धिता सिद्धसेविता कपिलो अभि महायोगी भगवान् पितराश्रमात् मातरं समनज्ञाप्य प्राहुदीचं दिशं ययुः सिद्धचारण गन्धर्भिः मुनिभिश्चाप्सरोगणैः स्तूयमान समुद्रेण तत्तार्हण निकेतनः हस्ते योगं समास्ताय सांख्याचार्यैरभिष्टुतः त्रयाणामपि लोहाणाम् उपशान्ति समाहितः एतन्निगदितं तावत् यत्पृष्टोऽहं दबाणः अभिरस्यच्च संवादः देवहूत्याश्च पावनः य इदम् अनुशृणोति यो अभिदत्ते कपिलमुनेः मदम् आत्मयोगगुह्यं भगवति कृतिः सुवर्णकेतौ उपलभते भगवत्पदारविन्दम् इति श्रीमद् भगवति कृतिः सुवर्णकेतौ उपलभते भगवत्पदारविन्दम् इति श्रीमद्भागवते महापुराणे वैयासिक्यम् अष्टादशसहस्र्यां पारमंस्यां संहितायां तृतीयस्कन्धे कापिलवाक्यानि त्रयोविंशत्यः इति तृतीयस्कन्धसमाप्तः। हरिः ओं तत्सत्। श्री हरे नमः, श्री हरे नमः, श्री हरे नमः। गोपिका जीवनस्मरण गोविंद गोविंद।
கொஞ்சம் ஆள் தான் போதும்ப்பா. எவ்வளோ நேரம் படிக்கிறது? கொஞ்சம் செமினா ஒன்று கொஞ்சம் ரிலாக்ஸ் பண்ணிட்டு அப்புறம் படிக்கலாம். ராம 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 அப்பா ராம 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 மூணாவது ஸ்கந்தத்தோடு பூர்த்தி பண்ணிடலாம். சீதாபதியே ராம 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 கோவிந்தா விஷ்ணு கோவிந்த கோவிந்தா ஜெய் ஜானகாந்த சுவாமி ஜெய ஜெய ராம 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 சீதாபதியே ராம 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 ராम श्री राम नाम संकीर्तन की जय। श्रीमद भागवत भवन की जय। राम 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 सकल सालमंडली की जय। आंजनेय स्वामी की जय। श्री राम नाम संकीर्तन की जय। श्री राम नाम संकीर्तन की जय। सकल सालमंडली की जय। राम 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 பூர்த்தி பண்ணிப்போம். ராம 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 அப்புறம் கொஞ்சம் இடைவெளி விட்டு படிக்கலாம். ராம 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 ராம